ॐ श्रीगजेन्द्रमोक्षं श्रीशुकोवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। गजेन्द्रवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशाय विधीमहि यस्मिन्निदं यतश्चेदं येनेदं यइदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्मनीदं निजमायैर्पितं क्वचिद् विभातं क्वचित् तत्तिरोहितम् अविद्यद्रक्साक्षिभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः। कालेन पञ्चत्वमितेषु कृष्णसो लोकेषु पालेषु च सर्वहेतुषु तस्मात् तदासीत् गहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवा ऋषया पदं विदुर्जन्तु पुनः कोऽर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणा समावतु दिद्रक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवा चरन्ति लोकाव्रतमव्रणं वने भूतात्मभूता सुहृदा समे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषाय आत्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमान्याय महार्णवाय नमोपवर्गाय परायणाय गुणार्णच्छन्नसिदून्मपाय तच्छोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागं गमस्वयं प्रकाशाय नमस्करोमि मादकप्रपन्ना पशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दशे भगवते व्रते नमस्ते आत्मात्मजाप्तग्रह वित्तजनेषु शक्तैर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तामभीष्वहृदे परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्तेष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययं करोतु मेदहृदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त्य आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्त आध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे
यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फल्ग्या च कलया कृताः यथार्चिषोऽग्ने सवितुर्गवस्तयो निर्यान्ति संयान्ति सकृन्स्वरोचिषा यथा यतोऽन्यं गुणसम्प्रवाहो बुद्धिर्मनकानि शरीरसर्गाः स वै न देवासुरमर्त्यतिर्यं न स्त्री न सन्नो न पुमान् न जन्तु नायं गुणाकर्म न सन्न चासन् निषेधशेषो जयतादशेषा जिजीविषेनाहमिहामुया किम् अनन्तवयश्चाव्रतये भयोन्या इच्छामि कालेन यस्य विप्लवास् तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्मा प्रणतोऽस्मि परं पदं योगरञ्जतकर्माणो हृदयोगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यमसह्यवेगा शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणां मनवाप्त्यवर्त्मने नायं वेदसमात्मानं यच्छक्त्याहन्दिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुकोवाच एवं गजेन्द्रमुपवर्णत निर्विशेषं ब्रह्मादयो विविधलिङ्गविविधाभिमाना नैते यदोपसस्रपूर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासात् स्तोत्रं निसंविधिविजयसंस्तुवभिः छन्दोमयेन गरुडेन समूह्यमानश्चक्रायुधोऽभ्यगमदासु यतो गजेन्द्र सोऽन्तःशरीरबलेन गृहीतयार्तो दृष्ट्वा गरुत्मतिहरिं ख उपात चक्रम् उत्क्षिप्य साम्बुजकरं गिरिमाह कृच्छ्रान् नारायणाखिल गुरु भगवन् नमस्ते तं वीक्ष्य पीडितमजा सहसावतीर्य सग्राहमास सरसा कृपयोज्जहार ग्राहाद्विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुचितुस्त्रियाणां श्रीगजेन्द्रमोक्षं सम्पूर्णम्। ईशुकोवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं गजेन्द्रवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशाय विधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्मनीदं निजमायैर्पितं क्वचिद् विभातं क्वचित् तत्तिरोहितम् अविद्यद्रक्साक्षिभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृष्णसो लोकेषु पालेषु च सर्वहेतुषु तस्मात् तदासीत् गहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवा ऋषया पदं विदुर्जन्तु पुनः कोऽर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणा समावतु दिद्रक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनियः सुसाधवा चरन्त्य लोकाव्रतमव्रणं वने भूतात्मभूतासुरदा समे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः
स्वमायया तान्यनुकालमृच्छति। तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता न कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषाय आत्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमान्याय महार्णवाय नमोपवर्गाय परायणाय गुणार्णच्छन्नसिदून्मपाय तच्छोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम गमस्वयं प्रकाशाय नमस्करोमि मादकप्रपन्ना पशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमो लयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दशे भगवते व्रते नमस्ते आत्मात्मजाप्तग्रह वित्तजनेषु शक्तैर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तामभीष्वहृदे परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्तेष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययं करोतु मेदहृदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त्य आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्त आध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फल्व्या च कलया कृताः यथार्चिषोऽग्ने सवितुर्गवस्तयो निर्यान्ति संयान्ति सकृन्स्वरोचिषा यथा यतोऽन्यं गुणसम्प्रवाहो बुद्धिर्मनकानि शरीरसर्गाः स वै न देवासुरमर्त्यतिर्यं न स्त्री न सन्नो न पुमान् न जन्तु नायं गुणाकर्म न सन्न चासन् निषेधशेषो जयतादशेषा जिजीविषेनाहमिहामुया किम् अनन्तवयश्चाव्रतये भयोन्या इच्छामि कालेन यस्य विप्लवास् तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्मा प्रणतोऽस्मि परं पदं योगरञ्जतकर्माणो हृदियोगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेगा सत्यत्यायाखिलधीगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणां मनवाप्यवर्त्मने नायं वेदसमात्मानं यच्छक्त्याहन्दिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुकोवाच एवं गजेन्द्रमुपवर्णत निर्विशेषं
ब्रह्मादयो विविधलिङ्गविविधाभिमाना नैते यदोपसस्रपूर्णिखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तद्वदात्मुपलभ्य जगन्निवासात् स्तोत्रं निसंविधिविजयैः संस्तुवभिः छन्दोमयेन गरुडेन समूह्यमानः चक्रायुधोऽभ्यगमदासु यतो गजेन्द्र सोऽन्तःशरीरबलेन गृहीतयार्तो दृष्ट्वा गरुत्मतिहरिं ख उपात चक्रम् उत्क्षिप्य साम्बुजकरं गिरिमाह कृच्छ्रान् नारायणाखिल गुरु भगवन् नमस्ते। तं वीक्ष्य पीडितमजा सहसावतीर्य सग्राहमास सरसा कृपयोज्जहार ग्राहाद्विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुचदुस्त्रियाणां श्रीगजेन्द्रमोक्षं सम्पूर्णम्। ईशुकोवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। गजेन्द्रवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशाय विधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्मनीदं निजमायैर्पितं क्वचिद् विभातं क्वच तत्तिरोहितम् अविद्यद्रक्साक्षिभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः। कालेन पञ्चत्वमितेषु कृष्णसो लोकेषु कालेषु च सर्वहेतुषु तस्मात् तदासीद्गहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवा ऋषया पदं विदुर्जन्तु पुनः कोऽर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणा समावतु दिद्रक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवा चरन्ति लोकाव्रतमव्रणं वने भूतात्मभूतासुहृदा समे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषाय आत्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमान्याय महार्णवाय नमोपवर्गाय परायणाय गुणार्णच्छन्नसिदून्मपाय तच्छोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागं गमस्वयं प्रकाशाय नमस्करोमि मादकप्रपन्ना पशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत
प्रत्यग्दसे भगवते व्रते नमस्ते। आत्मात्मजाप्तग्रह वित्तजनेषु शक्तैः दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तामभीष्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय। यं धर्मकामार्थविमुक्तिकामा भजन्तेष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययं करोतु मेधाहृदयो विमोक्षणम्। एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त्य आनन्दसमुद्रमग्नाः। तमक्षरं ब्रह्म परं परेशम् अव्यक्त आध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे। यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फल्ग्या च कलया कृताः। यथार्चिषोऽग्ने सवितुर्गवस्तयो निर्यान्ति संयान्ति सक्रन्स्वरोचिषा यथा यतोऽन्यं गुणसम्प्रवाहो बुद्धिर्मनकानि शरीरसर्गाः। स वै न देवासुरमर्त्यतिर्यं न स्त्री न सन्नो न पुमान् न जन्तु नायं गुणाकर्म न सन्न चासन् निषेधशेषो जयतादशेषा जिजीविषेनाहमिहामुया किम् अनन्तवयश्चाव्रतये भयोन्या इच्छामि कालेन यस्य विप्लवास् तस्यात्मलोकावरणस्य मोक्षं। सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्मा प्रणतोऽस्मि परं पदं। योगरञ्जितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं। नमो नमस्तुभ्यमसह्यवेगा शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणां मनवाप्त्यवर्त्मने। नायं वेदसमात्मानं यच्छक्त्याहन्धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुकोवाच एवं गजेन्द्रमुपवर्णत निर्विशेषं ब्रह्मादयो विविधलिङ्गविविधाभिमाना नैते यदोपसस्रपूर्णिखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तद्वदात्मुपलभ्य जगन्निवासात्। स्तोत्रं निशम्य दिविजैः छन्दोमयेन गरुडेन समूह्यमानः चक्रायुधोऽभ्यगमदासु यतो गजेन्द्र सोऽन्तःशरीरबलेन गृहीतयार्तो दृष्ट्वा गरुत्मतिहरिं ख उपात चक्रम् उत्क्षिप्य साम्बुजकरं गिरिमाह कृच्छ्रान् नारायणाखिल गुरु भगवन् नमस्ते। तं वीक्ष्य पीडितमजा सहसावतीर्य सग्राहमास सरसा कृपयोज्जहार। ग्राहाद्विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुचदुस्त्रियाणां। श्रीगजेन्द्रमोक्षं सम्पूर्णम्। ईशुकोवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। गजेन्द्रवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशाय विधीमहि। यस्मिन्निदं यतश्चेदं येनेदं यइदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं। यः स्वात्मनीदं निजमायै अर्पितं क्वचिद् विभातं क्वच तत्तिरोहितं
अविद्यद्रक्साक्षिभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः। कालेन पञ्चत्वमितेषु कृष्णसो लोकेषु पालेषु च सर्वहेतुषु तस्मात् तदासीत् गहनं गभीरं यस्तस्य पारे विविराजते विभुः। न यस्य देवा ऋषया पदं विदुर्जन्तु पुनः कोऽर्हति गन्तुमीरितुं। यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणा समावतु। दिद्रक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवा चरन्च लोकाव्रतमव्रणं वने। भूतात्मभूता सुहृदा समे गतिः न विद्यते यस्य च जन्म कर्म वा। न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति। तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे। नम आत्मप्रदीपाय साक्षिणे परमात्मने। नमो गिरां विदूराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता। न कैवल्यनाथाय निर्वाणसुखसंविदे। नमः शान्ताय घोराय मूढाय गुणधर्मिणे। निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे। पुरुषायात्ममूलाय मूलप्रकृतये नमः। सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदाभासाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमान्याय महार्णवाय। नमोपवर्गाय परायणाय गुणार्णच्छन्नसिदून्मपाय तच्छोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागं गमस्वयं प्रकाशाय नमस्करोमि। मादकप्रपन्ना पशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय। श्वासेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दशे भगवते व्रते नमस्ते। आत्मात्मजाप्तग्रह वित्तजनेषु शक्तैर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तामभीष्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय। यं धर्मकामार्थविमुक्तिकामा भजन्तेष्टां गतिमाप्नुवन्ति। किं त्वाशिशोरात्यपि देहमव्ययं करोतु मेदहृदयो विमोक्षणम्। एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः। अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त्य आनन्दसमुद्रमग्नाः। तमक्षरं ब्रह्म परं परेशम् अव्यक्त आध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे। यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फल्ग्या च कलया कृताः। यथार्चिषोऽग्ने सवितुर्गवस्तयो निर्यान्ति संयान्ति सकृन्स्वरोचिषा। यथा यतोऽन्यं गुणसम्प्रवाहो बुद्धिर्मनकानि शरीरसर्गाः। स वै न देवासुरमर्त्यतिर्यं न स्त्री न सन्नो न पुमान् न जन्तु नायं गुणाकर्म न सन्न चासन्। निषेधशेषो दैतादशेषा जिजीविषेणाहमिहामुया किं
अनन्तवयश्चाव्रतये भयोन्या इच्छामि कालेन यस्य विप्लवास् तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्मा प्रणतोऽस्मि परं पदं योगरञ्जतकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्य वेगा सत्यत्यायाखिलधीगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणां मनवाप्यवर्त्मने नायं वेदसमात्मानं यच्छक्त्याहन्दिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुकोवाच एवं गजेन्द्रमुपवर्णत निर्विशेषं ब्रह्मादयो विविधलिङ्गविविधाभिमाना नैते यदोपसस्रपूर्णिखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तद्वदात्मुपलभ्य जगन्निवासास् स्तोत्रं निसंविधिविजयैः संस्तुवभि छन्दोमयेन गरुडेन समूह्यमानस् चक्रायुधोऽप्यगमदासु यतो गजेन्द्र सोऽन्तःशरीरबलेन गृहीतयार्तो दृष्ट्वा गरुत्मतिहरिं ख उपात चक्रम् उत्क्षिप्य साम्बुजकरं गिरिमाह पृच्छान् नारायणाखिल गुरु भगवन् नमस्ते तं वीक्ष्य पीडितमजा सहसावतीर्य सग्राहमासु सरसा कृपयोज्जहार ग्राहाद्विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुचितुस्त्रियाणां श्रीगजेन्द्रमोक्षं सम्पूर्णम्। ईशुकोवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं गजेन्द्रवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशाय विधीमहि यस्मिन्निदं यतश्चेदं येनेदं यदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्मनीदं निजमायैर्पितं क्वचिद् विभातं क्वच तत्तिरोहितम् अविद्यद्रक्साक्षिभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृष्णसो लोकेषु कालेषु च सर्वहेतुषु तस्मात् तदासीत् गहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवा ऋषया पदं विदुर्जन्तु पुनः कोऽर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणा समावतु दिद्रक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनियः सुसाधवा चरन्त्य लोकाव्रतमव्रणं वने भूतात्मभूतासुहृदा समे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता न कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय
नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषाय आत्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमान्याय महार्णवाय नमोपवर्गाय परायणाय गुणार्णच्छन्नसिदून्मपाय तच्छोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागं गमस्वयं प्रकाशाय नमस्करोमि मादकप्रपन्ना पशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दसे भगवते व्रते नमस्ते आत्मात्मजाप्तग्रह वित्तजनेषु शक्तैर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तामभीष्वहृदे परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्तेष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययं करोतु मेदहृदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त्य आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्त आध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फल्व्या च कलया कृताः यथार्चिषोऽग्ने सवितुर्गवस्तयो निर्यान्ति संयान्ति सक्रन्स्वरोचिषा यथा यतोऽन्यं गुणसम्प्रवाहो बुद्धिर्मनकानि शरीरसर्गाः स वै न देवासुरमर्त्यतिर्यं न स्त्री न सन्नो न पुमान् न जन्तु नायं गुणाकर्म न सन्न चासन् निषेधशेषो दैतादशेषा जिजीविषेनाहमिहामुया किम् अनन्तवयश्चाव्रतये भयोन्या इच्छामि कालेन यस्य विप्लवास्तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्मा प्रणतोऽस्मि परं पदं योगरञ्जतकर्माणो हृदयोगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यमसह्यवेगा शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणां मनवाप्त्यवर्त्मने नायं वेदसमात्मानं यच्छक्त्याहन्धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुकोवाच एवं गजेन्द्रमुपवर्णत निर्विशेषं ब्रह्मादयो विविधलिङ्गविविधाभिमाना नैते यदोपसस्रपूर्णिखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तद्वदात्मुपलभ्य जगन्निवासात् स्तोत्रं निसंविधिविजयसंस्तुवभि छन्दोमयेन गरुडेन समूह्यमानश्चक्रायुधोऽप्यगमदासु यतो गजेन्द्र सोऽन्तःशरीरबलेन गृहीतयार्तो दृष्ट्वा गरुत्मतिहरिं ख उपात चक्रम् उत्क्षिप्य साम्बुजकरं गिरिमाह कृच्छ्रान् नारायणाखिल गुरु भगवन् नमस्ते
तं वीक्ष्य पीडितमजा सहसावतीर्य सग्राहमास सरसा कृपयोज्जहार ग्राहाद्विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुचदुस्त्रियाणां श्रीगजेन्द्रमोक्षं सम्पूर्णम्।